सद्गुणं नारायणाय परिपूर्णगुणार्णवाय विश्वोदयस्थितिलयो नीतिप्रदाय ज्ञानप्रदाय विबुधासुरसौख्यदुःख तत्कारणाय वितताय नमो नमस्ते। सत्यष्टाकेसरीनाथोद्भुतोद्भुत दीप्तिमान नाशे हृदयप्रहतं सत्यपराक्रम कौस्तुभं पूज्याय राघवेन्द्राय सत्यधर्मरताय च भजतां कल्पवृक्षाय नमदां कामधेनवे। अत्र उपस्थित गुरुचरणान् नमस्कृत्य तथापि मम विषयं वेदवाक्यानां नास्ति अनुवादकत्वम् इति विषयं विष्णुतत्त्वविवरणे यथा टीकाकृत्पादाय विवरणं करोति तथैव क्रमेण संग्रहेण अहम् अनुवादं कर्तुं किञ्चित् प्रयत्नं करोमि। इदानीम् अग्रे सदागमैकविज्ञेयम् इत्यनेन सर्वोत्तमत्वादिगुणविशिष्ट नारायणप्रतिपादने एव भवति सर्वशास्त्राणाम् अन्वयः इति वदतः आचार्याणां प्रति अद्वैतिनः वदन्ति। यद्यपि स आत्मा तत्त्वमसि इत्यादि वाक्यानां सद्भावे सर्वे शास्त्राणाम् अन्वयः कुत्र भवति? जीवेश्वर अभेदकथने नाम ऐक्यकथने एव भवति इति तेषाम् अभिप्रायः। सम्प्रति आचार्यः उक्तवान् जीवेश्वर ऐक्यविषये नास्ति कोऽपि प्रमाणं, तथापि स आत्मा तत्त्वमसि इत्यादि वाक्यानां विरोधः द्वासुपर्णा सयुजा द्वे ब्रह्मणे वेदितव्ये इत्यादि भेदवाक्यानां विरोधे तेषाम् अप्रामाण्यं साधितुं भवति इति आचार्यः उक्तवान्। तत्र ते पुनः प्रश्नं कुर्वन्ति प्रतिवादी, इदानीं जीवेश्वरभेदः तु प्रत्यक्षेण सिद्ध्यति, तथापि तदेव भेदविषयम् आगमः वदन्ति चेत् तेषाम् अनुवादकत्वं स्यात् इति तेषाम् आक्षेपस्य स्वरूपः। इदानीं तत्र आचार्यः इदानीं वदति नास्ति भेदवाक्यानाम् अनुवादकत्वं, यद्यपि ईश्वरसिद्धिः तु आगमेनैव भवति। तत्र विवरणं करोति टीकाकृत्पादाः। इदानीम् ईश्वरसिद्धिः कथं भवति? जीवः तु प्रत्यक्षेण सिद्धः, तथापि ईश्वरसिद्धिः कथं भवति भवतानुसारेण? प्रत्यक्षेण भवति वा? यद्यपि ईश्वरः तु ईश्वरः तु इन्द्रियागोचरः, अतीन्द्रियत्वात् ईश्वरः तु अगोचरः, नाम इन्द्रियस्य विषय संस्पर्शाभावात् किं भवति? इन्द्रिय अगोचरत्वं भवति। अतः प्रत्यक्षेण ईश्वरः सिद्ध्यति इति वक्तुं न शक्यते। तथा न वयम् अनुमानेन साधयामः। अनुमानेन यथाक्रमेण तार्किकः यथा उक्तं कार्यत्वादि अनुमानेन, नाम विमतं सकर्तृकं कार्यत्वात् घटपटादिवत् इति अनुमानं तार्किकैः यथा कृतं तथैव अनुमानेन वयम् ईश्वरं साधयामः इति चेत् तत्रापि आचार्यः उत्तरं दत्तवान्। यस्य अनुमानस्य नास्ति प्रत्यक्षसहायः वा यस्य अनुमानस्य नास्ति आगमसहायः तेनैव अनुमानेन वयम् ईश्वरं साधयामः इति तु आशा। तथैव इति भवद्भिरुक्तं, तथैव वयं साधयामः इति के? वयं के? नैयायिकाः एव। तेन उक्तक्रमेण इदानीं प्रतिपक्षः वदति तथा क्रमेण वयमपि ईश्वरं साधयामः। तेन अनुमानेन नाम विमतं सकर्तकं कार्यत्वात् तार्किकानाम् अनुमानः। तेनैव साधयामः, तेन साधयामः इति चेत् तत्रापि आचार्यः उक्तवान् यस्य अनुमानस्य नास्ति प्रत्यक्षसहायः वा यस्य अनुमानस्य नास्ति आगमसहायः तेषाम् अनुमानस्य उपाधिदोषं वक्तुं शक्नुमः। उपाधिदोषः भवति, तथा तेषाम् अनुमानस्य प्रतिपक्षानुमानमपि वक्तुं शक्यते। ते तु दुष्परिहार्यम् इति आचार्यः निरूपितवान्। अतः अनुमानेनापि ईश्वरसिद्धिः न भवति, केवलानुमानेन ईश्वरसिद्धिः न भवति इति आचार्याणाम् अभिप्रायेण। अतः भेदागमानां विरोधे ऐक्यागमनाबाधः भवत्येव, तेषां दुर्बलत्वं सिद्ध्यति एव। अतः भेदागमानाम् अनुवादकत्वं न सिद्ध्यति, ऐक्यागमानाम् एव अप्रामाण्यं सिद्ध्यति इति अग्रे आचार्यः निरूपयति। पुनः इदानीम् आचार्यः वदति न केवलं
नाम यत्रोक्रमेण न केवलं तथा यत्रोक्रम यथा उक्तं तथा परन्तु प्रत्यक्षानुमानेन प्रत्यक्षानुमानेन ईश्वरसिद्धिः भवति भौतप्रकारेण सिद्धिः भवति तथापि अनेन ऐक्यागमानामेव अप्रामाण्यं सिद्ध्यति। इदानीं भेदः आम् भेदस्य अनुवादकत्वम् उक्तं खलु परैः भेदस्य अनुवादकत्वम् उक्तं भेदः प्रत्यक्षेण सिद्धः खलु भेदः प्रत्यक्षेण सिद्धः तमेव भेदम् आगमः वदति तमेव भेदम् आगमः वदति परन्तु भवान् किम् उक्तवान् ईश्वरसिद्धिः न भवति अहं किञ्चित् विषयं तत्र उक्तवान् अहं करोमि तदेव न तु ईश्वरः तु प्रत्यक्षेण न सिद्ध्यति तथा अनुमानेन अपि न सिद्ध्यति अनेन किं सिद्ध्यते इदानीं वेदः कथं वक्तुं शक्यते इति चेत् इदानीं सद्भ्याम् अधिकरणप्रतियोगिभ्याम् अभावः प्रतीयते इति न्यायानुसारेण इदानीं वयं जीवं प्रतियोगी इति स्वीकृत्य ईश्वरम् अनुयोगी इति स्वीकृत्य भेदज्ञानं न भवति। भेदप्रतीतिः कथं तथा ईश्वरप्रतियोगी अस्ति ई जीव अग्रे क्षेपि नाम जीवं प्रतियोगी इति स्वीकृत्य ईश्वरम् अनुयोगी इति स्वीकृत्यापि भेदप्रतीतिः न भवति। ईश्वरसिद्धिरेव न स्यात् खलु ईश्वरसिद्धिः अनुमाने ईश्वरसिद्धिः न भवति तथा प्रत्यक्षापि ईश्वरसिद्धिः न भवति इति कृत्वा तत्र भेदप्रतीतिरेव न भवति। तथा ईश्वरं प्रतियोगी इति स्वीकृत्य तथा जीवम् अनुयोगी इति स्वीकृत्य तथापि तत्र भेदसिद्धिः अपि न भवति ईश्वरसिद्धिरेव न भवति इति कृत्वा कथम् अनुवादकत्वं वक्तुं शक्यते इति आचार्याणां प्रश्नः। अतः भेदवाक्यानाम् अनुवादकत्वं न सिद्ध्यति भवता उक्तप्रकारेण इति आचार्यः अग्रे निरूपयति। तथापि सद्भ्याम् इत्यस्ति सद्भ्याम् अधिकरणप्रतियोगिभ्याम् अभावानेव सिद्ध्यति ज्ञानम् आवश्यकम् इति कुत्र अस्ति? सद्भ्याम् इत्यस्य अर्थः कः? सद्भ्याम् इत्यर्थः अधिकरण नाम अधिकरणप्रतियोगी भवतः सद्भ्याम् इति शब्दस्य अर्थः कः? यथा घट इति पदस्य पर्यायशब्दः कलशः नाम घटशब्दस्य कम्बुग्रीवादिवत् पदार्थः तद्वदेव सद्भ्याम् इत्यस्य अर्थः कः अस्ति इति नाम ज्ञानस्य अधिकरणप्रतियोगिभ्याम् अभावः निरूप्यते। निरूप्यते इत्यस्य अर्थः कः? जायते ज्ञायते तत्रापि तथापि अग्रे इदानीं ईश्वरसिद्धिः नास्ति ईश्वरः नास्ति अथवा अनुवादकत्वं नास्ति तथापि इदानीम् अनुवादकत्वं नातो वैयर्थरूपेण ते वदति अवैयर्थरूपेण तेषाम् अप्रमाणं वदामः। नाम प्रमाणान्तरेण एकस्य विषयसिद्धिः भवति तदेव विषयम् आगमाः वदन्ति चेत् तेषां वैयर्थरूपेण अनुवादकत्वं भवति नाम अप्रामाण्यं प्रमाणान्तरसिद्धस्य अर्थस्य पुनः अन्येन प्रमाणेन यदि अस्माभिः उच्यते चेत् तत्र दार्ढ्यं भवति। तदपि अग्रे आचार्यः निरूपयति तत् प्रमाणं द्वयं तत्र कारणं द्वयमपि ददति। अस्तु इदानीं यथा अवकाशं इदानीम् अग्रे अपि समयः न भवति इति परन्तु किञ्चित् अनुवादकत्वं कदाचित् यदा प्रयोजनम् अस्ति नाम यदा स्वज्ञानार्थं कृतम् अनुमानं यथा नाम स्वार्थानुमानं परार्थानुमानं यदा सर्वेषां सिद्धं भवति इदानीं विषयं तदा परार्थानुमानं क्रियते चेत् तदा तस्य अनुवादकत्वम् आचार्याः अपि वदन्ति। परन्तु स्वार्थानुमानं यदा क्रियते नाम किञ्चित् दृष्टिः भवति नाम विषयस्य तदा अनुमानं स्वार्थानुमानम् अथ अन्तःकरणे क्रियते चेत् तदा तेषाम् अनुमानमपि अनुवादकत्वं वक्तुं न शक्यते इत्यादि कारणम् अत्र दीयते। इदानीं प्रत्यक्षानुमानेन भेदसिद्धिः भवति इति चेदपि अनेन ऐक्यागमानामेव अप्रामाण्यं सिद्ध्यति इति निरूपयति। तत् कथं
इति चेत् इदानीं प्रत्यक्षानुमानेन जीवेश्वरभेदः सिद्ध्यति इति चेत् तेषां विरोधः तु ऐक्यागमानामेव भवति। परन्तु संवादरूपेण भेदागमानां प्राबल्यं सिद्ध्यति इति कृत्वा प्रबल भेदागमानां विरोधे दुर्बल ऐक्यागमानाम् अप्रामाण्यं सिद्ध्यति इति आचार्यः वदति। इदानीं दुर्बल यद्यपि दोषशङ्का कलङ्कितत्वात् प्रत्यक्षानुमानो तेषां दौर्बल्यं सिद्ध्यति सर्वेषां अङ्गीक्रियते। तथा अपौरुषत्वात् आगमानां प्राबल्यं वर्तते। अतः भवतः दुर्बल प्रत्यक्षानुमानेन कथं प्रबल आगमानाम् ऐक्यागमानानां बाधां वर्तुं शक्यते भवन्तः इति प्रश्ने ते वक्ति चेत् तेषां प्रति तदेव न्यायम् आचार्यः वदन्ति। नाम भवानपि किं करोति इदानीम् अभेद नाम प्रत्यक्षानुमानेन भेदः सिद्ध्यति, तेनैव कारणेन अनुवादः कर्तुं सिद्ध्यति इति भवन्तः तथापि वक्तुं शक्यते भवन्तः इति आचार्यः समाबलेन तेषां ऐक्यागमानां प्रतिषेधः भवति इति वदति। यद्यपि अन्यप्रमाणम् अनपेक्ष्य स्वबोधकसामग्रीणाम् एव द्वासुपर्णा संयुजा इति वाक्यानि बोधयन्ति, तत्र अनुवादकं वक्तुं न शक्यते इति निरूपयति। इदानीं न केवलं समबलप्रमाणेन समबलप्रमाणविरोधेन ऐक्यागमानां प्रतिषेधः भवति, परन्तु अत्र बलवत् कारणानि भवन्ति इति अग्रे निरूपयति। बलवत् प्रमाणविरोधेनापि ऐक्यागमानां अप्रामाण्यं सिद्ध्यति इति वदति आचार्यः। अत्र अग्रे नाम यद्यपि प्रत्यक्ष अनुमानात् आगमस्यैव प्राबल्यः वस्तुतः वर्तते, परन्तु यत्र प्रत्यक्षानुमानो उपजीव्यानि प्रत्यक्षानुमाने यत्र प्रत्यक्षानुमानानि यत्र उपजीव्यानि भवन्ति तत्र उपजीव्यविरोधे उपजीवकस्य आगमस्य अप्रामाण्यं स्वीकर्तव्यम् इति निरूपयति। इदानीम् अस्मिन् पक्षे नाम ऐक्यागमानाम् अस्ति उपजीवकत्वं, तत् कथम् इति आचार्यः निरूपयति। इदानीं स आत्मा तत्त्वमसि इत्यादि वाक्यानि किं कुर्वन्ति? तत्त्वमसि इत्यादि वाक्यानि जीवं विषयीकृत्य तस्य ईश्वरेण सह अभेदं बोधयन्ति। तथा नेहना नास्ति किञ्चन इति वाक्यानि जीवेश्वरौ विषयीकृत्य तयोः परस्पर अभेदं बोधयन्ति। अस्मिन् पक्षद्वयेपि जीवस्य तथा ईश्वरस्य ईश्वरसिद्धिः अपेक्षा जीवस्य सिद्धिः ईश्वरसिद्धिः आगमवाक्यानि अपेक्षते। तयोः सिद्धिः कथं भवति इति चेत् प्रत्यक्षानुमानेन भवति इति वक्तव्यम्। नाम इदानीं प्रत्यक्षानुमानानि उपजीव्यानि तथा आगमवाक्यानि उपजीवकानि। इदानीं प्रत्यक्षानुमानानां विरोधे नाम प्रत्यक्षानुमानेन भेदः सिद्ध्यति इति प्रबलकारणविरोधे दुर्बल आगमानि बाध्यन्ते। अतः अनेन ऐक्यागमानाम् अप्रामाण्येव बलवत्कारणेन सिद्ध्यति। नाम उपजीव्यविरोधे तेषाणामेव अप्रामाण्यं सिद्ध्यति इति उक्तं भवति। अस्मिन् उपरि ते पुनः प्रश्नं कुर्वन्ति, यद्यपि नाम कथं भवतु नाम ऐक्यागमानां प्रत्यक्षागमौ प्रत्यक्षागमानि उपजीव्यानि भवन्तु, प्रत्यक्षानुमानि उपजीव्यानि भवन्तु, परन्तु तेषां विरोधः मास्तु
इति ते इदानीं वदन्ति। कथं चेत् इदानीम् अनुमानेन ईश्वरसिद्धिः भवति, तथा प्रत्यक्षेण जीवसिद्धिः भवति। परन्तु अस्य भेदः तु प्रत्यक्षानुमाने न सिद्ध्यति। यदि भेदस्य नाम प्रत्यक्षागमसिद्धभेदेन एव वयम् उपजीव्यविरोधः वदामः, भेद एव न सिद्ध्यति। तथापि भवन्तः कथं तथा वक्तुं शक्यते इति चेत् तत्र आचार्यः उक्तवान्, इदानीं जीवस्य सिद्धिः तु कार्यत्वादि अनुमानेन भवान् साधितुम् अर्हन्ति। परन्तु अनेन किं सिद्ध्यति? सर्वकर्तृत्वादि गुणविशिष्ट ईश्वरः अनेन सिद्ध्यति। तथा साक्षी किं करोति? तद्विरुद्धगुणोपेतं स्वां जीवम् अनुभवति। अतः विरुद्धस्वभावः नाम सर्वकर्तृत्वम् अत्र अस्ति। अत्र अल्पकर्तृत्वं जीवे अस्ति, सर्वज्ञत्वं ईश्वरे भवति, अल्पज्ञत्वं जीवे सम्भवति इति अनुभवसिद्धिः इति अनुभवं साक्षी करोति। अतः इति अनुभवविरोधेन वयं आख्यागमानाम् अनुभवविरोधेन ऐक्यागमानाम् अप्रामाण्यं साधयामः इति आचार्यः उक्तवान् अत्र। तथापि ते अस्योपरि पुनः प्रश्नं कुर्वन्ति, तथा कथं कर्तुं शक्यते भवन्तः? यद्यपि इदानीं ऐक्यागमानां विरोधे एव साक्षिणः अनुभवस्य अप्रमाण्यं वक्तुं शक्यते। तथापि भवन्तः साक्षी अनुभवविरोधे कथं ऐक्यागमानाम् अप्रामाण्यं भवान् वदितुं शक्नुवन्तः इति ते प्रश्नं कुर्वन्ति चेत् तत्र आचार्यः उक्तवान्, साक्षी तु सर्वेषां प्रमाणानां प्रामाण्यनिश्चायकः साक्षी। नाम अत्र जीवेश्वरभेदविषयेपि साक्षी साक्षीव प्रमाणं गृह्णाति, तथा ऐक्यागमानां विषयेपि साक्षिरेव प्रामाण्यं गृह्णाति। इदानीम् एकस्य विषये नाम जीवेश्वरभेदविषये अप्रामाण्यं स्यात्, तथा ऐक्यागमानां प्रामाण्यविषये तेषां प्रामाण्यं स्यात् इति वक्तव्ये साक्षी विविचरितः भवति इति कृत्वा साक्षिणः अनुभवप्रमाण्यं स्वीकर्तव्यमेव। साक्ष्यनुभवस्वीकरणेन उपजीव्यविरोधः ऐक्यागमानां भवति। अनेन बलवत्कारणेनापि नाम स्वाभाविकबलवतः उपजीव्यविरोधे उपजीवकहानि भवति इति कृत्वा ऐक्यागमानामेव अप्रामाण्यम् अनेन सिद्ध्यति इति बलवत्कारणम् एकं ददाति श्रीमदाचार्यः। तथा अन्यत् कारणमपि ददाति, नाम ऐक्यागमानाम् अप्रामाण्यम् इत्यस्य अर्थः वयं प्रामाण्यम् अङ्गीक्रियते सर्वेषामपि आगमनं सर्वेषाम् अस्माभिः प्रामाण्यं प्रामाण्यं नाम यथा दृश्यते नाम तथा अर्थान्तरं करणीयं भवति। नाम ऐक्यागमानामपि नाम अर्थान्तरं नाम तत्त्वमसि इत्यस्य कः अर्थः अस्माकं मते तत्त्वम् असि इति नाम जीवं विषयीकृत्य तत्त्वं प्रतिबिम्बरूपः असि इत्यपि एकः व्याख्यानम् अहं दृष्टवान्। तथा अत्र तत् सदृशः तथा अनेकानि अत्र कारणानि अत्र उक्तं भवन्ति एकम् अहं दत्तवान् इति अर्थान्तरं करणीयं भवति इति अस्माकम् अभिप्रायः। तथा अग्रे अत्र अन्यत् कारणम् अपि दास्यन्ति, नाम बहुप्रमाणविरोधेनापि ऐक्यागमानाम् अप्रामाण्येव सिद्ध्यति इति आचार्यः उक्तवान्। बहुप्रमाणविरोधः नाम किम् इति ते प्रश्नं कुर्वन्ति। बहुप्रमाणं नाम एकविषये एव प्रमाणानि बहूनि भवन्ति वा विभिन्नविषयानि तत्र भवन्ति इति अग्रे विषये तेषां प्रमाणानि भवन्ति इति तेषाम् आक्षेपस्वरूपः। इदानीम् एकविषये सर्वे प्रमाणानि एकविषये एव भवन्ति इति चेत् तथा द्वितीयादिप्रमाणानाम् अनुवादकत्वं स्यात्, वैयर्थरूपेण तेषाम् अप्रामाण्यं साधयामः। तथा
तथा विभिन्नानि प्रमाणानि विभिन्नानि विषयानि प्रमाणानि इति चेत् तदा भूत्वा हानिरेव भवति। नाम बलवत्प्रमाणविरोधः एव न जायते इति तेषाम् आक्षेपस्वरूपः। अत्र आचार्याः उत्तरं दास्यन्ति। नाम इदानीं संवादरूपेण यदि बहुप्रमाणानां ग्रहणं भवति चेत् तत्र नास्ति अनुवादकत्वम् इति आचार्यः निरूपयति। नाम तत्र आचार्यः निरूपयति। नाम इदानीं यद्यपि भेदविषये इदानीम् एकप्रमाणेन भेदविषयकज्ञानः भवति, परन्तु तज्ज्ञानं कथञ्चित् दूषितं भवति, नाम शङ्काग्रस्तः भवति चेत् तथा द्वितीयानि प्रमाणानि किं कुर्वन्ति इदानीं निश्शङ्काप्रवृत्तिकारणेन तेषां सार्थक्यं भवति। नाम द्वितीयादिप्रमाणानां वैयर्थं नास्ति, तेषां निश्शङ्काप्रवृत्तिरूपप्रयोजनम् अस्ति इति निरूपयति। तथा पूर्वः ते प्रश्नं कुर्वन्ति, इदानीं द्वितीयादिप्रमाणानि प्रथमप्रमाणवत् समबलवत्तत्वात् कथं द्वितीयादिप्रमाणेन निश्शङ्काप्रवृत्तिः जायते द्वितीयादिप्रमाणेन इति चेत् यदा प्रमाणानि सहकार्यसहितेन भवति तदा तेषाम् अधिकं बलवत्वात् निश्शङ्काप्रवृत्तिः जायते इति चेत् तत्र एक उदाहरणमपि दास्यन्ति। कोऽपि वनचरस्य वाक्येन पर्वतो वह्निमान् इति कश्चन वचने शङ्का भवति चेत् तथा द्वितीयादिवचनेपि तथैव शङ्का जायते चेत् तथा पर्वतस्य समीपे गत्वा प्रत्यक्षीकरणेन नाम अग्निसाक्षात्करणेन यथा निश्शङ्का प्रवृत्तिः जायते, नाम अत्र अपरोक्षरूप अत्र सहकारी अस्ति प्रत्यक्षदर्शनेन, अतः सहकार्यबलेन यथा निश्शङ्का प्रवृत्तिः जायते तदा प्रत्यक्षानुमानेन सिद्ध अभेदविषये यदि शङ्का जायते चेत् तथा द्वासुपर्णा इत्यादि आगमवाक्येन तत्र अपौरुषेयत्वादि सहकारिबलेन निश्शङ्का प्रवृत्तिः जायते इति आचार्यः अत्र विषयं निरूपयति। तत्र विशेषः अस्ति अपरोक्षत्वम्। अत्र कः विशेषः? अपौरुषेयत्वम् इति विशेषः जायते। अपौरुषेयत्वम् विशेषेण अत्र जायते इति कृत्वा अनेन किं सिद्ध्यति, समबलेनापि ऐक्यवाक्यानां प्रामाण्यं वक्तुं न शक्यते। ततः अत्र समबलप्रमाणविरोधादपि अप्रामाण्येन सिद्ध्यति। तथा बहुप्रमाणविरोधेनापि नाम उपजीव्यविरोधेन बहुप्रमाणविरोधेनापि ऐक्यागमानाम् अप्रामाण्यम् एव सिद्ध्यति इति विषयं निरूपयति श्रीमदाचार्यः। मम अनुवादे बहु दोषाः भवन्ति, तथापि मम व्याकरणेपि बहु दोषाः सन्ति, तथापि भवन्तः समाधानेन श्रुत्वा बहु अनुग्रहं कृतं।